आरती के बाद दर्शन कतार शुरू। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ॐ विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवामृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। अजं रुक्मिणी प्राणसञ्जीवनन्दं परं धाम कैवल्यमेकं तुरीयं प्रसन्नं प्रपन्नार्तिहं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातःपूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अतदुपः वनस्पतिर्सोद्भूतो गन्धाढ्यो गन्धोत्तमः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि साज्जन्तवर्तिसंयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः दीपं दर्शयामि। दीपानान्तरेण उपहारनैवेद्यं निवेदयामि। चतुष्कोणमण्डलं कृतवान् तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष्य धेनुमुदराम् अमृते कृतय ग्रासमुदरां प्रादृशेत सतयन्त्वरतेन प्रविञ्चामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करद्वरदनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि। तथा च मङ्गल आरार्तिक्य दीपं दर्शयामि। शिरडी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा याहो याहो अवघे जन करो बाबा सेवंदन साई सेवंदन करो बाबा सेवंदन गणु मने बाबा साये भाव पाव माझे आये पाव माझे आये भाव पाव माझे आये। श्री सच्चिदानंद सद्गुरु। साईनाथ महाराज की जय। ओम साईराम। सर्व साई भक्तांना कळविण्यात येते की श्रींचे दर्शनानंतर उदीप्रसाद काउंटरजवळ नाश्ता पाकिट व श्रींचे महाप्रसाद भोजनाकरता टोकन कूपन देण्यात येणार आहे। तरी सर्व साई भक्तांनी सदर टोकन वा कूपन घेऊनच नाश्ता पाकिट घेण्यासाठी व श्रींचे महाप्रसाद भोजनाकरिता श्री साई प्रसादालयात जाण्याचे करावे ही नम्र विनंती। ओम साईराम। ओम साई राम। सभी साई भक्तों को ये सूचित किया जाता है कि साई बाबा जी के दर्शन के बाद उदी प्रसाद काउंटर के पास नाश्ता पाकिट और श्री साई बाबा के महाप्रसाद भोजन का टोकन दिया जाएगा। सभी साई भक्तों से निवेदन है कि यह टोकन लेकर ही।